नमो नमः महोदयः। नमः नमः नमो नमः महोदय। महोदय गुरुभ्यः नमः। नमो नमः सर। मधुलिका जी महोदय हसति अत्र उपविश्य मध्ये मध्ये पश्यतु मध्ये मध्ये दर्शनं करोति। शिष्यरूपेण सा तत्र तिष्ठति इति शब्दं न स्वीकरोति। सा गुरुत्वं प्रदर्शयति। यद्यपि विभागे तु यस् सर् कथितवती अस्ति। अस्तु पप्पू कुमार। आं महोदय, प्रारम्भं कुर्मः महोदयः। महोदयः, अद्य अहमेव मङ्गलाचरणं करोमि। शोभनम्। अस्तु महोदय। सर्वेभ्यः नमः। या सृष्टिः स्रष्टुराद्या वहति विधिहुतं, या हविर्या च होत्री, ये द्वे कालं विधत्तः श्रुतिविषयगुणा, या स्थिता व्याप्य विश्वम्, या माहुः सर्वबीज प्रकृतिरिति अया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशः। नमो नमः महोदयः। इदानीं अद्य अस्यां दशविकक्षायाम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि महोदयः। मंगलाचरणं सम्यक् रूपेण जातं। वस्तुतः अयं श्लोकः बहुभिः मया अनेकैः आचार्यैः अपि श्रुतमस्ति। ते महोदय अत्र हास्यं करोति, यतोहि एषा अपि श्रुतवती अस्ति। अनेके उच्चारणे दोषं कुर्वन्ति, परन्तु भवतः प्रायः निर्दिष्टम् आसीत्, किन्तु भवान् स्थानद्वये किञ्चित् त्वरां कृतवान्, शीघ्रतां कृतवान्। कुत्र कुत्र ये द्वे कालं पृथक्, द्वे इत्यत्र उच्चारणे आं महोदयः। सम्यक् नासीत्। भवान् तु यूट्यूब् मध्ये करोति, पुनः द्रक्ष्यति, पुनश्च प्रत्यक्षाभिप्रपन्नः इत्यत्रापि प्रत्यक्षशब्दस्य उच्चारणे अपि दोषः आसीत्। अस्तु, परन्तु बहु सम्यक् आसीत्। भवतु नाम सम्प्रति तृतीयस्य प्रकाशस्य आरम्भः। वस्तुतः धनञ्जयेन वस्तुनेता रसस्तेषां भेदकः इति यदुक्तमस्ति, तद्विषये अहं बारम्बारं कथयामि। वस्तुतः इदं वाक्यं बहु महत्त्वपूर्णम् अस्ति, यतोहि नाटकादिषु अथवा रूपकादिषु विवेच्यं यद् भवति तत् इत्थमेव तत्र त्रयः बिन्दवः भवन्ति। अस्तु,
विवेचनम् अभवत् पुनः नेत्री विवेचनं जातम् अधुना तु करणीयम् आसीत् रस विवेचनं परन्तु रस विवेचनम् अत्र चतुर्थे अस्ति चतुर्थे प्रकाशे चत्वारः एव प्रकाशाः सन्ति तर्हि चतुर्थे प्रकाशे रसस्य विवेचनम् अस्ति परन्तु मध्ये तेन दशरूपकानां विवेचनं कृतमस्ति वस्तुतः नाम अस्ति दशरूपकम् अतएव दशरूपकानां तु विवेचनं करणीयमेव आसीत् अतएव अत्र पूर्वं सः दशरूपकानां विवेचनं करोति तृतीये प्रकाशे चतुर्थे सः करिष्यति रस अत्र प्रथमा कारिका अस्ति तत्र उक्तमस्ति प्रकृतित्वादथान्येषां भूयो रसपरिग्रहात् सम्पूर्णलक्षणत्वाच्च पूर्वं नाटकमुच्यते यः कथयति यत् पूर्वं नाटकमुच्यते सर्वप्रथमम् अहं नाटकानां विवेचनं करोमि नाटकतत्त्वस्य विवेचनं करोमि किमर्थं तर्हि अत्र अस्ति सम्पूर्णलक्षणत्वात् नाटकेष्वेव पूर्णतया लक्षणानि प्राप्यन्ते सर्वाणि लक्षणानि नाटकेषु प्राप्यन्ते नाटकमेव तु सर्वाधिकं महत्त्वपूर्णं भवति दशरूपकेषु अतएव नाटकेषु रूपकेषु सर्वाधिकं महत्त्वपूर्णं नाटकं भवति अतएव अहं सर्वप्रथमं नाटकस्य विवेचनं करोमि उपरि किमस्ति प्रकृतित्वात् अथ अन्येषाम् अर्थात अन्य रूपकानां कृते नाटकं प्रकृतित्वात् प्रकृति रूपेण अस्ति प्रकृति विकृति इति विषये भवन्तः जानन्ति अर्थात प्रारंभिक रूपेण स्वभाव रूपेण नाटकमेव भवति तेनैव प्रभाविताः भवन्ति अन्यानि रूपकाणि अतएव प्रकृतित्वात् अन्येषां प्रकृतित्वात् अर्थात प्रकरणादीनां इदं नाटकं तत्र महत्वपूर्णं भवति अब तत्र भूयो रसपरिग्रहात् अत्र रसपरिग्रह रसानामपि विवेचनम् अत्र नाटकेषु मुख्यतया भवति अतएव अहं सर्वप्रथमं नाटकतत्त्वस्य विवेचनं करोमि तर्हि प्रकृतित्वात् अन्येषां प्रकृतित्वात् प्रकरणादीनां प्रकृतित्वात् अहम् अनन्यः भूयः रसपरिग्रहात् पूर्णतया तत्र रसस्य परिग्रहः जायते रसस्य उल्लेखः जायते रसस्य सन्निवेशः जायते अतएव सम्पूर्णलक्षणत्वात् पुनश्च सर्वाणि लक्षणानि नाटकेषु प्राप्यन्ते अतः अहं प्रथमतया नाटकस्यैव विवेचनं करोमि इति सः प्रतिज्ञावाक्यं कृतवान् अस्ति तृतीयप्रकाशस्य आरम्भे वस्तुतः मया वेदान्तसारे उक्तमासीत् यत् चत्वारः अनुबन्धाः तर्हि अनुबन्धाः कस्मिन्नपि कार्ये भवितुमर्हन्ति लघु कार्यमपि अस्माकम् अस्ति तत्रापि एते चत्वारः अनुबन्धाः भविष्यन्ति एव तथैव तृतीयप्रकाशस्य यः अनुबन्धः अस्ति तस्य अत्र प्रारम्भः तर्हि कः विषयः तत्र भविष्यति तृतीयप्रकाशे सः विषयः आगतः अस्ति अनुबन्धः के अधिकारी विषयः सम्बन्धः प्रयोजनं च अस्तु केवलं स्मरणार्थं
पुनः द्वितीयायां कारिकायां पूर्वरङ्गं विधायादौ सूत्रधारे निनिर्गते भविष्य तद्वदपरः काव्यमास्थापयन् नटः। पूर्वरङ्गं विधायादौ आदौ पूर्वरङ्गं विधाय सूत्रधारे विनिर्गते अर्थात पूर्वरङ्गं विधाय पूर्वरङ्गं समाप्य यदा सूत्रधारः विनिर्गतः भवति अर्थात रङ्गमञ्चतः गतः भवति तदनन्तरं प्रविश्य तद्वत् अपरः काव्यम् आस्थापयेत् नटः। नटः अन्यः कोऽपि अभिनेता। नटः इत्यत्र अनेन अभिप्रायः जायते यत् पुरुषपात्रम् एव भवति। तर्हि कोऽपि अभिनेता कीदृशः सः अभिनेता तद्वत् यथा सूत्रधारः भवति तथैव सूत्रधारवदेव कोऽपि नटः प्रविश्य रङ्गमञ्चोपरि आगत्य काव्यम् आस्थापयेत्। काव्यम् अर्थात् अत्र नाटकं रूपकम् आस्थापयेत् रूपकस्य स्थापनां कुर्यात्। अत्र एषः यः विषयः अस्ति नाटककारैः सर्वं तथैव क्रियते एषः विषयः नास्ति। अनेके नाटककाराः भिन्नभिन्नदृष्ट्या नाटकानां प्रारम्भं कुर्वन्ति। तत्र सर्वप्रथमः नाटककारः यः अधुना प्राप्तः भवति इत्थं नास्ति यत् सः एव प्रथमः नाटककारः अस्ति, परन्तु प्राप्तेषु नाटककारेषु सर्वप्रथमः अस्ति भासः। भासविषये प्रायः शतवर्षपूर्वं किञ्चित् अधिकं भासविषये ज्ञानं जातमस्ति। पूर्वम् अस्माभिः कालिदासस्य नाटके ज्ञातमस्ति यत् भाससौमिल्यकविपुत्रादीनां नाटके विद्यमाने मम नाटकानां प्रति प्रीतिः कथं भविष्यति वाक्यं किञ्चित् भिन्नमस्ति। तर्हि इत्थम् एषः प्रश्नः आगच्छति कालिदाससम्मुखमपि। अर्थात् कालिदाससमये न्यूनातिन्यूनम् एते त्रयः नाटककाराः अतीव प्रसिद्धाः आसन्। भाससौमिल्यकविपुत्राः। परन्तु केवलं तेषां नाम एव प्राप्यते स्म। 1909 से लेकर 1914 तक अर्थात प्रायः शतवर्ष पूर्वं टी गणपति शास्त्री महोदयः केरलेषु एतेषां नाटकानां प्राप्तिम् अकरोत्। कदापि एषः विषयः मया पूर्वमपि उक्तः अस्ति। तस्मिन् समये सम्भवतः मम स्मरणे न जातमासीत् यत् कुत्र सः प्राप्तवान् आसीत्। कोऽपि अधुना कथयिष्यति। अधुना मम स्मरणे अस्ति, परन्तु केवलं मम प्रश्नः अस्ति यत् केषां पार्श्वे भासस्य नाटकानि आसन्। संभवतः चाक्यार आसन्। सत्यं चाक्याराणां पार्श्वे एतानि नाटकानि आसन्। चाक्याराः
ते अभिनेता राहतील, नाट्यमण्डली आसीत्। यथा विभिन्नेषु प्रान्तेषु नाट्यमण्डल्यः भवन्ति, तथैव केरलेषु या नाट्यमण्डली एका प्रसिद्धा अस्ति सा एव अस्ति चाक्यार् इति नाट्यमण्डली। तर्हि चाक्याराणां पार्श्वे एतानि नाटकानि आसन्। सामान्यतया ज्ञायते यत् प्रायः 30 नाटकानि आसन्, परन्तु 13 एव नाटकानि प्राप्तानि। त्रयोदश नाटकेष्वपि चारुदत्तं पूर्णतया नास्ति प्राप्तम्। अत एव सर्वेषु नाटकेषु अन्ते लिखितमस्ति समाप्तोऽयं ग्रन्थः, परन्तु तत्र समाप्तोऽयं ग्रन्थः इति नास्ति, तत्र इति चतुर्थोऽङ्कः एव लिखितः अस्ति। अस्तु, तर्हि इत्थं, परन्तु सः किं करोति? सः प्रस्तावनानन्तरं प्रविशति सूत्रधार इत्थं कृत्वा सर्वाणि नाटकानि तस्य आगच्छन्ति। अर्थात् तत्र स्वयमेव प्रस्तावना करणीया भविष्यति इति निर्देशः अस्ति। अत एव नाटककारैः यत्र तत्र परिवर्तनं कृतम् अस्ति। अत्रापि यः विषयः धनञ्जयन् अस्ति तत्र तर्हि तत्रापि किञ्चित् यत् कथितमस्ति तत् सर्वं नाटककारैः तथैव स्वीकृतमस्ति इति नास्ति। तथापि धनञ्जय अनुसारं विषयः अत्र आगच्छति यत् केन प्रकारेण नाटकानाम् आरम्भः स्यात्। तर्हि सः कथयति यत् पूर्वरङ्गं विधाय आदौ पूर्वरङ्गं विधाय पूर्वरङ्गं रङ्गं रङ्ग इति शब्दः किं? रञ्जयति, प्रसादयति जनान् इति रङ्ग। अर्थात् यया जनाः प्रसन्नाः क्रियन्ते, तर्हि पूर्वरङ्गं विधाय अर्थात् पूर्वरङ्गस्य कार्यं समाप्य तदनन्तरं यदा सूत्रधारः गच्छति, अर्थात् सूत्रधारस्य कार्यमस्ति यः पूर्वरङ्गस्य स्थापनां कुर्यात्। यदा सः पूर्वरङ्गस्य स्थापनां कृतवान् तदनन्तरं तद्वत् एव कोऽपि अन्यः नटः आगत्य काव्यम् आस्थापयेत्, काव्यस्य स्थापनां कुर्यात्, अर्थात् स्थापकः सः भविष्यति। यतोहि स्थापनां करोति अत एव स्थापकः सः वक्तुं शक्यते। तर्हि इत्थम् अत्र विवेचनमस्ति। तदनन्तरम् अत्र अस्ति तृतीया कारिका अस्ति। दिव्यमर्त्येश तद्रूपो मिश्रमन्यतरस्तयोः सूचयेत् वस्तुबीजं वा मुखं पात्रमथापि वा। अत्र धनिकेन तृतीयायां कारिकायां बहु विषयाः विवेचिताः सन्ति। तेषां विषयाणां विवेचनम् अहम् अधुना नैव करोमि। तस्य ज्ञानं भवद्भिः कर्तुं इष्यते तर्हि करिष्यन्ति। अस्तु, तृतीयायां कारिकायाम् अस्ति दिव्यमर्त्येश तद्रूपो मिश्रम् अन्यतरस्तयोः सूचयेत् वस्तु बीजं वा मुखं पात्रम् अथापि वा। दिव्यं मर्त्ये, अत्र द्वन्द्वसमासः अस्ति। दिव्यं च मर्त्यं च दिव्यमर्त्ये। फलं फले फलानि तथैव मर्त्यं मर्त्ये मर्त्यानि, अतएव दिव्यमर्त्ये। अर्थात् दिव्यं च मर्त्यं च दिव्यमर्त्ये।
तर्हि दिव्यं भवेत् अथवा मर्त्यं भवेत् तद्रूपः मिश्रम् अन्यतरयोः पुनश्च मिश्री कृत्वा अर्थात दिव्य मर्त्योः मिश्रणं विधाय अन्यतरस्तयोः द्वयोः मध्ये अन्यतर शब्दः एकवारं मया उक्तः अस्ति तरप् प्रत्ययः तमप् प्रत्ययश्च तरप् प्रत्ययः कम्पेरेटिव् डिग्री मध्ये भवति अत्र तरप् प्रत्ययः अस्ति अर्थात् द्वयोः मध्ये कोऽपि एकः मिश्रम् अन्यतरस्तयोः अर्थात् द्वयोः मध्ये किमपि एकं स्वीकृत्य सूचयेत् वस्तु बीजं वा मुखं पात्रम् अथापि वा केन प्रकारेण सः स्थापकः नटः यः अस्ति सः नाटकस्य आरम्भं कुर्यात् एतस्मिन् विषये उक्तमस्ति यत् सः नटः यः भविष्यति सः कथावस्तुनः अथवा नाटकस्य स्थापनां कुर्यात् केन प्रकारेण कुर्यात् एतस्मिन् विषये चत्वारः विषयाः सन्ति यत् चतुर्षु प्रकारेषु किमपि एकं प्रकारं स्वीकृत्य सः नाटकीय वस्तुनः आरम्भं कुर्यात् के चत्वारः सन्ति तत्र उक्तमस्ति सूचयेत् वस्तु बीजं मुखं पात्रं वस्तु अर्थात् कथावस्तु वस्तु इत्यस्य मया बारम्बारम् अनेके पर्यायाः उक्ताः सन्ति वस्तु अर्थात् कथावस्तु कथानकं वृत्तम् इतिवृत्तं पुनश्च एकं नाम मया दत्तमासीत् संविधानकम् यद्यपि संविधानक शब्द अत्रापि अस्ति एव तर्हि वस्तुनः स्थापनां कृत्वा अर्थात् किं वस्तु नाटके विवेच्यमस्ति नाटके कस्य वस्तुनः वर्णनं भविष्यति तस्य निर्देशपूर्वकं सः नटः नाटकस्य आरम्भं कुर्यात् अथवा बीजं तत्र प्रदर्श्य बीजं किं कथावस्तुनः तत्र अर्थप्रकृतयः पञ्च सन्ति बीजं बिन्दु पताका प्रकटीकार्य रूपेण तर्हि बीजस्य स्थापनां कुर्वन् सः नाटकस्य आरम्भं कुर्यात् अर्थात् अथवा कथावस्तुनः स्थापनं कथावस्तुनि वस्तु किम् अस्ति अस्माकं नाट्यस्य तस्य प्रतिपादनं कुर्वन् अथवा कथावस्तुनि केवलं बीजस्य स्थापनां कुर्वन् अथवा मुखसन्धे मुखं प्रतिमुखं गर्भं निर्वहणम् एतानि पञ्च सन्धयः सन्ति पञ्चसन्धिषु मध्ये मुखस्य स्थापनां कृत्वा अथवा पात्रम् अथापि वा पात्रस्य उल्लेखं कुर्वन् सः नाटकस्य आरम्भं कुर्यात् यथा बहु प्रसिद्धमस्ति नाटकम् अस्माकं विज्ञानशाकुन्तलं तत्र कीदृशमस्ति चतुर्षु मध्ये कीदृशं तत्र नाटकस्य ठीक है आरम्भः अस्ति तस्मिन् विषये तत्र किमस्ति यत् सः सूत्रधारः कथयति एष राजेव दुष्यन्तः सारङ्गेणाभिरभसा नटी या अस्ति सा
एकां गीतिं श्रावयति, तया गीत्या सः इत्थं प्रभावितः भवति यत् सः विस्मृतो, तस्य विस्मरणं जायते यत् किमर्थं वयम् आगताः। तदा सा स्मारयति। तस्मिन् समये सः कथयति, अहं भवत्याः गीतेन तथैव अपहरितः येन प्रकारेण अयं दुष्यन्तः एकेन सारङ्गेण एकेन मृगेण अपहरितः भवति। तदनन्तरं किं भवति, यत् राजा दुष्यन्तः मृगस्य अनुसरणं कृत्वा रङ्गमञ्चोपरि आगच्छति। तर्हि इत्थं पात्रस्य उल्लेखपूर्वकं तत्र नाटकस्य आरम्भः। इत्थमेव सर्वेषां उदाहरणानि प्राप्यन्ते। तर्हि इत्थं यः स्थापकः भविष्यति, अर्थात् सूत्रधारानन्तरं यः नटः आगच्छति रङ्गमञ्चोपरि, सः नाटकस्य आरम्भं केन प्रकारेण कुर्यात्। तत्र उक्तमस्ति यत् वस्तुनः उल्लेखपूर्वकं, बीजस्य उल्लेखपूर्वकं, मुखसन्धेः उल्लेखपूर्वकं अथवा पात्राणाम् उल्लेखपूर्वकं सः तस्य नाटकस्य आरम्भं कुर्यात्। पुनश्च तानि नाटकानि कथं भवेयुः, तत्र अस्ति यत् तन्नाटकं दिव्यं भवेत्, मर्त्यं भवेत्, अथवा द्वयोः मिश्रणं कृत्वा दिव्यं मर्त्यं च भवेत्। कश्चित् अंशः दिव्यरूपेण भवेत्, कश्चित् अंशः मर्त्यरूपेण भवेत्। अनेन प्रकारेण तत्र द्वयोः समन्वयः भवेत्। इत्थं नाटकेषु दिव्यं कथावस्तु भवेत्, मर्त्यं कथावस्तु भवेत्। मर्त्यम् अर्थात् मृत्युलोकस्य, पुनश्च मिश्रणेन द्वयोः मिश्रणं भवेत्। तर्हि इत्थं दिव्यमर्त्ये च तद्रूपो मिश्रम् अन्यतरस्तयोः सूचयेत् वस्तु बीजं वा मुखं पात्रं तथा। अस्तु, तृतीयायां कारिकायाम् इत्थं जातम्। अधुना अग्रे सरामः। कारिकायाम् अस्ति चतुर्थे श्लोके, रङ्गं प्रसाद्य मधुरैः श्लोकैः काव्यार्थसूचकैः ऋतुं कञ्चिदुपादाय भारतीं वृत्तिमाश्रयेत्। अत्र अस्ति यत् रङ्गं प्रसाद्य मधुरैः श्लोकैः काव्यार्थसूचकैः श्लोकैः मधुरैः श्लोकैः काव्यार्थसूचकैः मधुरैः श्लोकैः रङ्गं प्रसाद्य प्रसादः अर्थात् भवन, प्रसादः प्रसन्नता। तर्हि प्रसाद्य अर्थात् रङ्गस्य प्रसादनं कृत्वा, रङ्गस्य मनोरञ्जनं कृत्वा, ऋतुं कञ्चित् उपादाय, कञ्चित् ऋतुम् उपादाय, षड् ऋतुषु मध्ये किमपि एकम् आदाय भारतीं वृत्तिम् आश्रयेत्। भारती वृत्तिद्वारा सः नटः नाटकस्य आरम्भं कुर्यात्। अत्र उक्तमस्ति यत् सः नटः
नटः यः भविष्यति सः किं करिष्यति? सः मधुरैः श्लोकैः काव्यार्थसूचकैः तत्र विशेषः अस्ति यत् काव्यार्थसूचना भवेत्। काव्यार्थम् अर्थात् नाट्यार्थम्। नाट्ये कः वस्तु किं वस्तु प्रतिपाद्यम् अस्ति तस्य उल्लेखः अपि भवेत्। तादृशं किञ्चित् मधुरश्लोकेन रंगमंचो रंगशालायां रंगम अर्थात तत्र रंगशालायां ये उपविष्टाः जनाः सन्ति तेषां प्रसादनं कृत्वा अर्थात श्लोकेषु इत्थं किञ्चित् भवेत् येन विषयस्य स्थापनमपि भवेत् पुनश्च तत्र रमणीयता अपि भवेत्। इत्थं रंगशालायां उपविष्टाः ये सामाजिकाः सन्ति सहृदयाः सन्ति तेषां प्रसादनं कृत्वा पुनश्च कञ्चित् ऋतुम् उपादाय एकं ऋतुम् आश्रित्य सः भारतीं वृत्तिमाश्रयेत्। भारती वृत्तेः आश्रयणं कुर्यात्। अत्र भारती वृत्तेः उल्लेखः जातः। यद्यपि द्वितीय प्रकाशे अपि भारती वृत्तेः उल्लेखः अस्ति परन्तु तत्र उक्तमासीत् यत् भारती वृत्तेः विवेचनम् अग्रे भविष्यति। अतएव तत्र भारती वृत्तेः विवेचनं विस्तरेण न दत्तमस्ति। अधुना भारती वृत्तेः अपि विवेचनं तृतीय प्रकाशे भविष्यति। तस्य अत्र उद्देशकथनम् अर्थात नामग्रहणं जातम्। अर्थात भारती वृत्त्या कञ्चित् ऋतुम् आश्रित्य मधुरैः श्लोकैः यत्र काव्ये अथवा नाटके किं प्रतिपाद्यमस्ति तस्यापि उल्लेखः भवेत्। इत्थं रंगशालायाम् उपस्थितान् सहृदयान् प्रसाद्य सः नटः नाटकस्य आरम्भं कुर्यात्। स्पष्टमस्ति। अग्रे पंचम कारिकायां भारती वृत्ति इत्यस्य उल्लेखः आगतः अस्ति। तर्हि भारती वृत्ति कीदृशी भवति? द्वितीय प्रकाशस्यान्ते उक्तमस्ति यत् चतस्रः वृत्तयः भवन्ति तत्र कैशिकी सात्वती आरभटी च। पुनः चतुर्थी वृत्ति अस्ति भारती। परन्तु तत्रैव उक्तमासीत् यत् अर्थप्रधाना वृत्तिः अस्ति वृत्तयः सन्ति तिस्रः कैशिकी सात्वती आरभटी च। परन्तु एषा भारती वृत्तिः कीदृशी भवति? या वाच्यप्रधाना शब्दप्रधाना एषा वृत्तिः भवति। तत्रैव भट्टोद्भटाः कथयन्ति यत् एका अन्या वृत्तिः भवेत् तस्य खण्डनं तत्र कृतमस्ति। अस्तु सः विषयः। तर्हि भारती या वृत्तिः अस्ति सा कीदृशी भवेत् अस्य उल्लेखः अत्र आगच्छति। भारती संस्कृतप्रायो वाग्व्यापारो नटाश्रयः वेदैः प्ररोचनायुक्तैर्वीथिप्रहसनामुखैः। अत्र उक्तमस्ति यत् भारतीया वृत्तिः भवति सा संस्कृतप्राया अर्थात प्रायः संस्कृतेनैव सर्वम्
भारती वृत्ते स्थापनम प्रायः संस्कृते नैव भवति। अर्थात प्रायः इत्यस्य अभिप्रायः अस्ति यत् अपवादरूपेण तत्र प्राकृतस्यापि उल्लेखः भवेत्, परन्तु प्रायः संस्कृतस्यैव उल्लेखः भवेत्। संस्कृतभाषया एव भारती वृत्तेः स्थापनं भवेत्। अतएव नटाश्रयः अर्थात पुरुष पात्रा अर्थात स्त्री पात्रं न स्त्री पात्रं न भविष्यति, अतएव सर्वं संस्कृतेन भविष्यति। पुनश्च वाक् व्यापार, वाण्या सह व्यापार। अरे वाण्या तो कैशिकी वृत्तिः अपि भवति, सात्वती वृत्तिः अपि भवति, आरवती वृत्तिः। मुख्यता भवति अर्थस्य, अत्र मुख्यता वाण्याः भवेत्। इत्थम् एषा प्रतीतिः अत्र जायते। अतएव भारती संस्कृतप्रायः भारती वृत्तिः अस्ति। अब वाक् व्यापारः नटाश्रयः वाक् व्यापारः भवेत्। नटाश्रयः भविष्यति, संस्कृतेन भविष्यति। भेदैः प्रयोजनायुक्तैर्वीथिप्रहसनामुखैः। अत्र भेदाः सन्ति। प्रयोजनायुक्तैः, प्ररोचनया युक्ता एषा वृत्तिः भवेत्। पुनः वीथि प्रहसनामुखैः, तत्र वीथि अपि किमर्हति, आमुखमपि भवितुमर्हति, आमुखमपि तत्र भवेत्। इत्थं भेदैः प्ररोचनायुक्तैः वीथि प्रहसनामुखैः, तत्र प्ररोचना भवेत्, वीथि भवेत्, प्रहसनं भवेत्, आमुखं च भवेत्। अर्थात् अस्य चत्वारः भेदाः भवितुमर्हन्ति भारतीयवृत्त्याः। के भेदाः? तत्र प्ररोचनारूपेण भारतीवृत्तिः भवेत्, वीथिरूपेण भवेत्, प्रहसनरूपेण भवेत्, आमुखरूपेण च अथवा भवेत्। वीथि इति शब्दः यः अस्ति, वस्तुतः वीथि एकं रूपकं भवति। 10 रूपकेषु मध्ये वीथि अपि एकं रूपकम् अस्ति, तथैव प्रहसनम् अपि एकं रूपकम् अस्ति। तर्हि तत्र तेषाम् उल्लेखः भविष्यति, परन्तु भारतीवृत्त्यां वीथे अपि उल्लेखः भवितुमर्हति, पुनश्च प्रहसनस्यापि उल्लेखः भवितुमर्हति, अथवा प्ररोचनायाः भवेत्, आमुखस्यापि भवेत्। अग्रे एषः विषयः स्पष्टः भविष्यति। इत्थं नाटकस्य आरम्भे सूत्रधारा यः सूत्रधारवत् यः कोऽपि अभिनेता आगच्छति, सः स्थापनां करिष्यति। तत्र स्थापनायां सः पूर्वरङ्गस्य प्रसादनं कृत्वा, पूर्वरङ्गस्य स्थापनं रङ्गं प्रसाद्य, अर्थात् रङ्गशाला मध्ये ये जनाः सन्ति तान् प्रसाद्य, पुनश्च सः भारती वृत्तिद्वारा सः कञ्चित् ऋतुम् आश्रित्य श्लोकादिकं श्रावयित्वा नाटकस्य आरम्भं कुर्यात्। तत्र भारतीवृत्त्यां कति भेदाः भवन्ति तस्य? तत्र प्ररोचना, वीथि, प्रहसनम्, आमुखं च। अस्तु।
तर्हि प्रथमः शब्दः अस्ति प्ररोचना इति। तर्हि का नाम प्ररोचना? प्ररोचना इति का? तद्विषये उक्तमस्ति उन्मुखीकरणं तत्र प्रशंसातः प्ररोचना। तत्र उन्मुखीकरणार्थम् उन्मुखीकरणम् उन्मुखीकरणम् इत्यत्र कः प्रत्ययः? च्वी प्रत्ययः महोदय। अभूत् तद्भावे इति सूत्रेण च्वी। तद्भावे च्वी। तर्हि च्वी प्रत्ययः अर्थात् उन्मुखीकरणम् अर्थात् यत् पूर्वम् उन्मुखं नासीत् तम् उन्मुखं कृत्वा इति उन्मुखीकरणम्। अर्थात् उन्मुखीकरणं तस्य सम्मुखीकरणं सम्मुखं कृत्वा तस्य प्रशंसातः नाटकं यत् भविष्यति तस्य नाटकस्य स्थापनार्थं ये सहृदयाः सन्ति तान् उन्मुखीकृत्य यत् प्रशंसावाक्यं भवति तत् प्रशंसावाक्यमेव प्ररोचना इति। वस्तुतः भवति यत् प्ररोचनायां स अभिनेता एतादृशं वस्तुं स्थापयति येन दर्शकाः ये भवन्ति ते नाट्ये किं भविष्यति एतस्मिन् विषये उत्सुकाः जायन्ते। उन्मुखीकरणम् अत्र उत्सुकीकरणमपि वक्तुं शक्यते। जनाः उत्सुकाः भविष्यन्ति यत् किं भविष्यति। तर्हि इत्थं यत् किञ्चित् भवति तत् उन्मुखीकरणं प्ररोचना इति। मम अनेके छात्राः ग्रन्थादिकस्य निर्माणं कुर्वन्ति। अत्र निवारणमहथा विराजते। तस्य बहूनि पुस्तकानि प्रकाशितानि सन्ति। सः एतेषां पुस्तकानां यदा प्रणयनं करोति मुद्रणकाले एषः कथयति यत् भवान् तत्र प्राक्कथनं लिखतु इति। तर्हि यत्र कुत्रापि मया प्राक्कथनं लिखितमस्ति तस्य नाम मया प्ररोचना दीयते। प्ररोचना इत्यस्य किमपि कः अभिप्रायः? अर्थात् तां प्ररोचनां पठित्वा कोऽपि तस्मिन् ग्रन्थे किमस्ति तस्य ज्ञानार्थं सः उत्सुको भवेत्। अतएव केवलं प्ररोचनया पृष्ठद्वयात्मकं पृष्ठत्रयात्मकं पृष्ठचतुष्टयात्मकं वा प्ररोचना भवति। तेनैव पाठकः यः भविष्यति सः उत्सुकः भविष्यति यत् अस्मिन् ग्रन्थे किमस्ति तस्य ज्ञानार्थं सः समुत्सुको भवेत्। तथैव नाटकेषु यः नटः भवति सः इत्थं विषयं स्थापयति येन दर्शकाः ये भवन्ति ते उन्मुखाः जायन्ते उत्सुकाः जायन्ते यत् अत्र किञ्चित् विशिष्टम् अस्माभिः प्राप्येत। इत्थम् उन्मुखीकरणार्थं यत् प्रशंसारूपेण विषयं
स्थापयति नटः तत् उन्मुखीकरणमेव प्ररोचना इति। अधुना स्पष्टः प्ररोचना का भवतु। तर्हि एकः इत्थमपि भवितुमर्हति यत् प्ररोचनायाम् इत्थं प्रतिपादनं भवेत् येन दर्शकाः तस्य ज्ञानार्थम् उत्सुकाः भवेयुः। अस्तु, तर्हि उन्मुखीकरणं तत्र प्रशंसातः प्ररोचना। अधुना प्रस्तावनाङ्गानि अत्र लिखितमस्ति। प्रस्तावना वस्तुतः आमुखाङ्गानि इति लेखनीयमासीत् मम पुस्तके तेन देवाप्रसाद रामजी उपाध्यायेन अत्र लिखितमस्ति। प्रस्तावनाङ्गानि प्रस्तावनाङ्गानि न, अत्र तु आमुख शब्दः अस्ति। आमुखम् एव प्रस्तावना उच्यते। नाट्यशास्त्रे उक्तमस्ति आमुखं तत्तु विज्ञेयं नाम्ना प्रस्तावनापि। आमुखम् एव प्रस्तावना इति कथ्यते। तर्हि प्रस्तावना अपि शब्दः आमुख इति शब्दः द्वावपि समानार्थकौ स्तः। अतएव यदा कदापि अहं प्ररोचना इति नाम न दत्वा प्रस्तावना इति नाम ददामि, आमुखम् इति नाम ददामि, प्राक्कथनम् इति नाम ददामि, तस्मिन् समये मम मनसि यः शब्दः आगतः तथैव लिखामि भवतु। परन्तु एते सर्वेपि समानार्थकाः एव प्रायः सन्ति। तर्हि वीथि प्रहसनं चापि स्वप्रसङ्गे विधास्यते। अत्र धनञ्जयः कथयति यत् वीथि प्रहसनं चापि स्वप्रसङ्गे अभिधास्यते। यदा कयोः प्रसङ्गः आगमिष्यति कस्य कयोः तो वीथि प्रहसनयोः। वीथि इत्यस्यापि प्रहसनस्यापि द्वयोः यदा प्रसङ्गः आगमिष्यति तदा तस्य विस्तरेण विवेचनं भविष्यति। यतोहि दशरूपकेषु मध्ये वीथि अपि एकं रूपकं भवति, प्रहसनम् अपि एकं रूपकं भवति। तर्हि तत्र विस्तरेण द्वयोः विवेचनं भविष्यति। अधुना प्ररोचनाया विवेचनं जातम्। अधुना अस्ति आमुखम्। चत्वारः विषयाः सन्ति: प्ररोचना, वीथि, प्रहसनम्, आमुखं च। तर्हि प्ररोचना का परिभाषा दत्ता, उन्मुखीकरणं तत्र प्रशंसातः प्ररोचना। अधुना प्रसङ्गः आसीत् वीथि इत्यस्य, तदनन्तरं प्रहसनस्य। तर्हि अत्र उक्तवान् धनञ्जयः यत् वीथि इत्यस्य विवेचनम् अग्रे प्रसङ्गानुसारम् आगमिष्यति, तथैव प्रहसनस्यापि विवेचनम् अग्रे आगमिष्यति। अतः अधुना चतुर्थस्य विवेचनं पूर्वं भवेत्। चतुर्थः किमस्ति? आमुखमिति। तर्हि विच्छङ्गान्यामुखाङ्गत्वात् उच्यन्ते त्रैव तत् पुनः सूत्रधारो नटीभूते मार्सं वाथ विदूषकं स्वकार्यं प्रस्तुताक्षेपी चित्रोक्त्या यत्तदामुखं प्रस्तावना वा तत्र स्युः कथोद्घातः प्रवृत्तकं प्रयोगातिशयश्चाथ विच्छङ्गानि त्रयोदश। इत्थमत्र आमुखम् इति किम् एतस्मिन् विषये विवेचनमस्ति यत् विच्छङ्गानि आमुखाङ्गानि आमुखाङ्गात्वात् उच्यन्ते अत्रैव तत्पुनः। वस्तुतः अस्ति किम्? आमुखस्य अनेकानि अङ्गानि, वीथ्याः अपि अनेकानि अङ्गानि, परन्तु द्वयोः मध्ये साम्यम् अस्ति।
यथा विध्यङ्गानि तथैव आमुखाङ्गानि। अतएव यदा आमुखाङ्गानि अत्र विवेचितानि भविष्यन्ति तत्र विध्यङ्गानि अपि भविष्यन्ति। अतएव यत् भवतु नाम वीथे विवेचनम् अग्रे भवेत्, परन्तु विध्यङ्गानां विवेचनम् अत्रैव धनञ्जयः कथयति यत् करिष्यामि, यतो हि आमुखाङ्गानि अपि तथैव भविष्यन्ति। अतएव विध्यङ्गानि आमुखाङ्गानि परस्परम् एकत्रैव कृत्वा विवेचनम् अत्र भविष्यति। यद्यपि वीथ्येः विवेचनम् अग्रे, अतएव विध्यङ्गानां विवेचनं तत्रैव करणीयमासीत्, परन्तु अत्र उच्यते किं यत् आमुखाङ्गानि अपि तथैव सन्ति, विध्यङ्गानि अपि तथैव सन्ति। अतएव अत्रैव आमुखाङ्गानि एतेषां विवेचनक्रमे विध्यङ्गानामपि विवेचनं भविष्यति। तर्हि विध्यङ्गान्यामुखाङ्गात्वात् उच्यन्ते त्रैव तत् पुनः अत्रैव अङ्गानि विध्यङ्गानि अपि आमुखाङ्गानि अपि उच्यन्ते पुनः। पूर्वं भवान् कथयतु यत् आमुखं किं? तर्हि आमुखस्य लक्षणम् अत्र अस्ति, सूत्रधारो न कीर्तूते मार्सवात विदूषकं स्वकार्यं प्रस्तुताक्षेपी चित्रोक्त्या यत् तदामुखं प्रस्तावनावत् तत्र स्युः कथोद्घातः प्रवृत्तकं प्रयोगातिशयश्चात विध्यङ्गानि त्रयोदश। अस्य विवेचनम् अपरस्मिन् दिवसे भविष्यति, यतो हि समयः अतिवाहितः। एषः नूतनः विषयः आगतः अस्ति, किं नाम आमुखम् इति, अथवा किं नाम प्रस्तावना इति। तर्हि तत्र चत्वारः विषयाः ये सन्ति, भारतीकृत्या सः नटः येषां विवेचनं कुर्यात् तेषु प्ररोचना विधि प्रासनम् आमुखं चास्ति। तर्हि प्ररोचनायाः विवेचनम् अभवत्, विद्धे प्रहसनस्य च विवेचनम् अग्रे भविष्यति। पुनश्च आमुखम् इति अस्ति, तर्हि आमुखस्य विवेचनम् अधुना अवशिष्टमस्ति, तस्य विस्तरेण विवेचनं करणीयमस्ति। अतएव अधुना समयः नास्ति, त्यजामः। भवतु अद्य यः विषयः आगतः तेषां विषये यदि केषाञ्चन मनसि कोऽपि प्रश्नः स्यात्। जी महोदय, नमो नमः। रामचलः वदनस्मि। कथयतु। अत्र प्ररोचना इति विषयप्रवेशः विवक्तुं शक्यते? विषयप्रवेशः। विषयप्रवेशः एव अस्ति, समीचीनं। परन्तु विषयप्रवेशः कीदृशः? येन उत्सुकता भवेत् यत् किमस्ति अग्रे। तर्हि इत्थं विषयप्रवेशः केवलं शुष्करूपेण विषयस्य स्थापनं न भवेत्, अपितु तत्र यः दर्शकः अस्ति तेषां मध्ये उत्सुकता या जागरणमपि भवेत्। तादृशी प्ररोचना भविष्यति। विषय तादृशः विषयप्रवेशः यस्मिन् विषयप्रवेशे जनानां मध्ये एका उत्सुकता भवेत् यत् किं भविष्यति नाटके। अस्तु महोदय, अत्र एषः वस्तु नेता रसस् तेषां भेदकः। रसं त्यक्त्वा अत्र विवेचनं भवति स्म, तो अत्र व्यतिक्रमं न भवति? किमपि वैज्ञानिकता अस्ति? धनञ्जयः स्वीकरोति किमपि विशेषता? नहीं सः कथयति यत् वस्तुतः तस्मिन् विषये विस्तरेण कथितवान् अस्ति। धनिकः अस्य विवेचनम् अस्य उल्लेखं कुर्वन् कथयति यद्यपि रसस्य विवेचनम् अधुना आवश्यकमासीत्,
परंतु तत् मध्ये यः लघु विषय अवशिष्टः अस्ति तस्यापि विवेचनं तु करणीयमेव अस्ति। 10 रूपकाणां विवेचनम्, अत एव मध्ये 10 रूपकाणां विवेचनम् अस्ति। वस्तुतः यदि अहं 10 रूपकस्य निर्माणे प्रवृत्तो भवेयम् तदा मया कृतमासीत् यत् 10 रूपकाणां विवेचनं कृत्वा तदनन्तरं वस्तुनेता रसानां विवेचनं करणीयमासीत्। मम मनसि यदि एषः भावः आगच्छेत् तदा अहम् इत्थं कृतवान् आसम्। मम अभिप्राय 10 रूपकाणां विवेचनं कृत्वा तदनन्तरं 10 रूपकेषु इत्थं वस्तुनेता रसस्तेषां भेदकाः भवन्ति तेषां विवेचनं भविष्यति। परन्तु 10 रूपकाणां नियमेव अस्ति न, अत एव मध्ये न अहं चिन्तितम् अत्र काव्यप्रकाशे अपि तथैव आगच्छति। एवं त्यक्त्वा अग्रे पुनः गच्छति तदा भवति काव्यप्रकाशे शब्दार्थो षगुणालङ्कृते पुनः प्राप्ति तद् ध्वनिभेदकं विवेचनं भवति अग्रे पुनः करोति। ध्वने विवेचनं करोति मम्मटः, ध्वनिमध्ये रसस्यापि विवेचनमस्ति। संलक्ष्यक्रमव्यङ्ग्यध्वनिः असंलक्ष्यक्रमव्यङ्ग्यध्वनिः ध्वनेः द्वौ भेदाः सन्ति, परन्तु द्वौ भेदौ मुख्यौ स्तः। संलक्ष्यक्रमव्यङ्ग्यध्वनिः असंलक्ष्यक्रमव्यङ्ग्यध्वनिश्च। तर्हि रसः किम्? रसः असंलक्ष्यक्रमव्यङ्ग्यध्वनिः एव रसः। असंलक्ष्यक्रमव्यङ्ग्यः इत्यस्य अभिप्रायः कः? यथा चिन्तयतु, मम गृहे अत्रैव गुलाबद्वयमस्ति। तत्र कमलस्य दलानि भवन्ति। तत्र यदि सूचिका प्रवेशिता भवेत्, केन प्रकारेण प्रथमतः चिन्तयतु यत् 25 दलानि सन्ति, 25 कथं सूचिका गता इति न प्रतीयते। यतोहि कोमलता तत्र विराजते। तथैव व्यङ्ग्यस्य क्रमः यदा संलक्षितः भवति सः एकः क्रमः, पुनश्च असंलक्ष्यक्रमः भवति, व्यङ्ग्यक्रमः संलक्षितः न भवति। यथा रसः, कथं रसः आगच्छति अस्य प्रति, अत एव सः ध्वनिः असंलक्ष्यक्रमव्यङ्ग्यः अस्ति। अर्थात् रसः अपि ध्वनिः एव, ध्वनिः एव रसः। परन्तु ध्वनेः एकः भेदः अस्ति, सः भेदः कः? असंलक्ष्यक्रमव्यङ्ग्यध्वनिः। तत्र इत्थं सूचिका केन प्रकारेण अन्तिमदलपर्यन्तं गतवती, अस्य ज्ञानं यथा न भवति तथैव रसस्य ज्ञानम् अस्माकं पार्श्वे कथम् आगतम् इति न प्रतीयते। अत एव ध्वनेः एव भेदः रसः इति मम्मटः प्रतिपादयति। केवलं मम्मटः न प्रतिपादयति, पूर्वमेव अनेके प्रतिपादितवन्तः सन्ति। अत एव ये ध्वनिवादिनः सन्ति ते रसमपि ध्वनेः मध्ये, ध्वनेः अन्तः एव स्वीकुर्वन्ति। भवतु समीचीनम्। अन्यः कोऽपि? परन्तु एषः भिन्नः विषयः अस्ति, अत्र प्रतिपाद्यः एषः नास्ति। भवान् मध्ये उक्तवान्, अत एव नमो नमः महोदय, पप्पू अस्मि अहं। यथा प्ररोचना इत्यादिकं सर्वम् आधुनिकेषु ग्रन्थेषु इदानीं दृश्यते, किन्तु प्राचीनतमाः ग्रन्थाः ये सन्ति तत्र प्ररोचना कुत्र अस्ति? सर्वत्र प्ररोचना न भवति। अत्र तु उक्तमेव अस्ति, प्ररोचना भवेत्, वीथि भवेत्, प्रहसनं भवेत् अथवा आमुखं भवेत्,
किन्तु तर्हि आमुखं प्रायः किन्तु प्रस्तावना एव प्रायः नाटकेषु भवति। किन्तु प्रस्तावनाद्वारा किन्तु साक्षात् महोदयः प्रस्तावना एव शाकुन्तलादिनाटकेषु किम् अस्ति? प्रस्तावना अस्ति। अस्तु महोदय। तो महोदय एते चत्वारः समानार्थी शब्दः किम्? न समानकार्ये एतेषु चतुर्षु मध्ये कोऽपि एकः प्रयोज्य नाटककारः इति कोऽपि एकः भेदः तत्र प्रयोज्यः भवेत् इति एव निर्देशः अस्ति। अस्तु भवतु। आं महोदय। महोदय अहं पूर्वरङ्गविषये किञ्चित् ज्ञातुम् इच्छामि। पूर्वरङ्गं विधाय अस्य प्रायः वस्तुतः नाट्यशास्त्रे विस्तरेण अस्ति यत् पूर्वं केन प्रकारेण नाट्यस्य आरम्भात् पूर्वं किं करणीयं। तर्हि सम्प्रत्यपि नाटकानि यदि भवन्ति तर्हि नाटकानां साक्षात् आरम्भः न भवति। तत्र किं क्रियते यत् पूर्वं वाद्यादिकं भवति, नृत्यादिकं, गीतादिकं किमपि इत्थं कृत्वा जनाः तावत् दर्शकाः उपस्थिताः भवन्ति तावत् किञ्चित् किञ्चित् कार्यं प्रचलति, तदनन्तरं नाटकस्य आरम्भः जायते। इत्थं न भवति प्रायः यत् साक्षात् नाटकस्य आरम्भः भवति। तर्हि इत्थं सर्वं यत् नृत्यगीतादिकं यत् किञ्चित् भवति तत् सर्वं पूर्वरङ्गरूपेण भवेत्, परन्तु अस्य उल्लेखः अस्य उपकारः न करोति। परन्तु नाट्यशास्त्रादिषु अस्य विवेचनम् अस्ति यत् पूर्वरङ्गम् इति किम्, पूर्वं किम्, नाटकस्य आरम्भात् पूर्वं किम्, तत्र किमपि अन्यत् भवेत्। नान्दी इति पूर्वरङ्गः भवितुं शक्यते वा? नान्दी अपि भवति, अतएव नान्द्यन्ते सूत्रधारः। नान्द्यन्ते नान्दी इति अस्ति, तदपि पूर्वरङ्गस्यैव विषयः अस्ति। यतोहि तत्र नान्द्या मङ्गलाचरणं क्रियते। नान्दी अपि अष्टपदा च नान्दी भवति, यत् तत्र एकः श्लोकः भवेत्, श्लोकद्वयं वा भवेत्, अनेन प्रकारेण नान्दी अर्थात् तत्र मङ्गलाचरणं। नान्दी स्वयं सूत्रधारेण भवेत् अथवा केनापि अन्येन भवेत्, एषः विषयः नाट्यशास्त्रे अस्ति। परन्तु नान्दी अपि पूर्वरङ्गेषु आगन्तुं शक्यते। यथा अहं जानामि प्रस्तावना इति अपि पूर्वरङ्गः इति कथ्यते न? प्रस्तावना तु अत्रैव अस्ति। प्रस्तावना तु भवेत्, प्रासन्नं भवेत् अथवा प्रस्तावना भवेत्, परन्तु भासस्य नाटकेषु प्रस्तावना नास्ति। तत्र प्रस्तावनानन्तरं सर्वं इत्थं भवति, इत्थं तत्र आगतमस्ति। न नान्द्यन्ते तदनन्तरं नास्ति, प्रस्तावना अपि तत्र अस्ति, नान्दी नास्ति। अभिज्ञानशाकुन्तलं अस्ति, नटीं एकं गीतं गायति, तत्र आमुखम् अस्ति, प्रस्तावना अस्ति। कालिदासस्य नाटकेषु प्रस्तावना अस्ति। तत्तु पूर्वरङ्गः नास्ति। पूर्वरङ्गस्य वस्तुतः उल्लेखः बहु स्पष्टता तत्र न प्रतीयते। भिन्न भिन्न नाट्यशास्त्रीय ग्रन्थेषु नाटकस्य आरम्भे यत् सर्वं पूर्वरङ्गस्य वक्तुं शक्यते।
अतएव गुरुरङ्गे किञ्चित् स्पष्टता नाट्यशास्त्रेषु नैव अस्ति, परन्तु नाट्यशास्त्रे भरतस्य नाट्यशास्त्रे गुरुरङ्गे भवतु। अस्तु। आं महोदय शान्तिमन्त्रं करोमि इदानीम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमः। नमो नमः महोदय। नमो नमः आचार्य।